श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम् नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ स्रक्कुण्डी शूलडमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठं सुमुखः पातु मे मुखम् जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यकृत् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाश्रुति ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्थाच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनम् राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आधिव्याधिभयात्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः बालोऽस्मत्तः पिशाचाभो जुनिट्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानन्दविनुर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यै देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सः देवान्ते तत्पदं व्रजेत् श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम् नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ स्रक्कुण्डी शूलडमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठं सुमुखः पातु मे मुखम् जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यकृत् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाश्रुति ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्थाच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनम् राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आधिव्याधिभयात्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः बालोऽस्मत्तः पिशाचाभो जुनिट्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानन्दविनुर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यै
देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सः देवान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम्। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलडमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठं सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यकृत् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाश्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्थाच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनम्। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आधिव्याधिभयात्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः। बालोस्मत्तः पिशाचाभो जुनिट्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानन्दविनुर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यै देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सः देवान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम्। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलडमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठं सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यकृत् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाश्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्थाच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनम्। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आधिव्याधिभयात्तिभ्यो दत्तात्रेयः सदावतु।
धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः बालोऽस्मत्तपिशाचाभो जुनिट्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानन्दविनुर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यै देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सः देवान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम् नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः कृपाळुः पातु हृदयं षड्भुजः पातु मे भुजौ स्रक्कुण्डीशूलडमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठं सुमुखः पातु मे मुखम् जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यकृत् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाश्रुति ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्थाच्च पृष्ठतः पार्श्वतोऽग्रतः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनम् राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः आधिव्याधिभयात्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यमनसूयानन्दवर्धनः बालोऽस्मत्तपिशाचाभो जुनिट्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः य एतद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानन्दविनुर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यै देवैरप्यपराजितः भुक्त्वात्र दिव्यान् भोगान् सः देवान्ते तत्पदं व्रजेत्।